सर्वेषां हार्दं स्वागतं। काशी हिंदू विश्वविद्यालयेन सञ्चाल्यमाने स्वयमित्याख्ये पाठ्यक्रमे परमलघुमञ्जूषायाः विहङ्गवीक्षणम् इति पाठ्यांशमानीय भवतां पुरस्तात् उपस्थिताः स्मः। परमलघुमञ्जूषा ग्रन्थे वैयाकरण आर्थिकविचाराः नैके अत्र विवृताः सन्ति इति इतः पूर्वम् अस्माभिः विवेचिताः नैके विषयाः। तत्र विशेषतः धात्वर्थ निपातार्थ लकारार्थादयः विषयाः अस्माभिः निरूपिताः। सम्प्रति वयम् अत्र नामार्थविषये आत्मानं व्यापारयामः। नामशब्दस्य अर्थः प्रातिपदिकम् इति अस्माभिः ह्यः विवेचितमेव आसीत्। वस्तुतः किमर्थं तस्य नाम इति नामकरणम् इति चेत् नमति स्वार्थं विशेषणीकरोति धात्वर्थं प्रति इति नाम इति उक्तम्। अर्थात् धात्वर्थे यद् विशेषणीभूतं भवति तदेव नाम इति उच्यते। तच्च प्रातिपदिकमेव इति अस्माभिः विवेचितम् आसीत्। तस्य प्रातिपदिकस्य कः अर्थः अथवा के अर्थाः भवितुम् अर्हन्ति इति विचारणायां तत्र अन्यैः दार्शनिकैः अपि स्वस्वविचाराः अत्र प्रस्तुताः सन्ति। विशेषतः मीमांसकाः नैयायिकाश्च एतत् सर्वम् आकलय्य तत्र भूषणे काचित् कारिका नामार्थविषये दृश्यते। एकं द्विकं त्रिकं चाथ चतुष्कं पंचकं तथा इति। अर्थात् एकं नामार्थः, द्विकं नामार्थः, त्रिकं नामार्थः, चतुष्कं नामार्थः, पंचकं नामार्थः इति क्रमेण एते विषयाः तत्र निरूपिताः सन्ति। एकम् इति पदेन जातिः, द्विकम् इति पदेन जाति व्यक्ति उभयमपि, त्रिकम् इति पदेन जाति व्यक्ति लिंगम् इति तृतीयपदार्थः, चतुष्कम् इति पदेन तावत् जाति व्यक्ति लिंग संख्या इति चतुष्कम्, पंचकम् इति कथनेन जाति व्यक्ति लिंग संख्या कारकम् इति पंचकं नामार्थः अथवा पंचकं प्रातिपदिकार्थः इति वैयाकरण निकाये अयं प्रसिद्धोऽयं विषयः। तत्र मीमांसकास्तावत् जाति शक्तिवादिनः भवन्ति। जातावेव शक्तिः इति तेषाम् आशयः। किमर्थं जातो शक्तिम् अङ्गीकुर्वन्ति इति चेत् तत्र जातो शक्ति अङ्गीकारे लाघवम् अस्ति इति तेषाम् आशयः। किमर्थमित्युक्ते व्यक्तीनाम् आनन्त्यात् जातिस्तु सर्वत्र एकैव दृश्यते। इदानीं घटत्वं नाम घटत्वजाति सर्वेषु घटेषु एकैव भवति इति कृत्वा जातिपक्षे लाघवम् अस्ति, व्यक्तिपक्षे व्यक्तीनाम् आनन्त्यात् गौरवमेव इति तेषाम् आशयः। किञ्च एकस्यां व्यक्तौ सकृत् स्वीकारे व्यक्तिपक्षे तावत् एकस्यां व्यक्तौ सकृत् शक्ति अङ्गीकारे द्वितीय व्यक्तौ तावत् पुनः तदर्थं पुनः शक्तिः अङ्गीकार्या भवति। तया शक्त्या पुनः तत्र अर्थबोधो न भवति इति कृत्वा एवं चेत् गौरवं भवति। अतः व्यक्तिपक्षः नाद्रीयते मीमांसकैः। तृतीयमपि कारणं ते प्रदर्शयन्ति यद् नागृहीतविशेषणा बुद्धिर्विशेष्ये उपजायते इति न्यायेन तत्र विशेषणे एव बुद्धिः प्रसरति इति कृत्वा विशेषणं नाम जातिरेव। अतः अनेन न्यायेनापि जातिपक्षः एव अङ्गीकृतो विद्यते इति कृत्वा जातिपक्षमेव समाश्रयन्ति मीमांसकाः। अद्य वयं व्यक्तिपक्षं किञ्चित् आलोचयामः। तत्र नैयायिकाः एतान् त्रीन् दोषान् याः विप्रतिपत्तयः मीमांसकैः प्रतिपादिता यदर्थं तैः जातिपक्षः अङ्गीकृतः, एतान् त्रीनपि दोषान् क्रमशः खण्डयित्वा नैयायिकाः व्यक्तिपक्षम् अपि अङ्गीकुर्वन्ति। तृतीयः तत्र अयमपि कश्चन क्लेशः आसीत् जातिपक्ष अङ्गीकारे। जातिपक्षे अङ्गीकारे एकत्र दोषो भवति। कुत्र इत्युक्ते गामानय इति कथनेन
गोत्वं तु आनेतुं न शक्यते। गोत्वं जातिस्तु आनेतुं न शक्यते इति कृत्वा तत्र लक्षणया तावत् लक्षकशब्दस्य आश्रयशब्दस्य लक्षणा इत्युक्ते जातिः यत्र आश्रीयते, जातिः यत्र आश्रिता अस्ति व्यक्तौ, लक्षणया तस्य बोधं कृत्वा तादृशस्थलेषु अर्थबोधो भवति इति तत्र लक्षणापक्षं आनयनादिषु क्रियासु अङ्गीकुर्वन्ति मीमांसकाः। अन्यथा गामानय इत्यत्र आनयनक्रियया सह जात्या सह आनयनक्रियायाः अन्वय अनुपपत्या तत्र तावत् अर्थबोधो न स्यात् इति कृत्वा तादृशेषु स्थलेषु लक्षणाम् अङ्गीकुर्वन्ति। लक्षणया आश्रयः नाम व्यक्तिः, व्यक्तौ लक्षणा अङ्गीक्रियते मीमांसकैः इति अयं विषयः ह्यः अस्माभिः निरूपितः एव आसीत्। किञ्चित् तत्र व्यक्तिपक्ष अङ्गीकारे एतान् त्रीन् दोषान् निवारय्य पुनः स्वपक्षम् उपस्थापयन्ति नैयायिकाः। तत् किञ्चिदद्य आलोचयामः। अद्य अस्माकं पाठ्यः विषयो भवति व्यक्तिवादप्रस्तावः। व्यक्तिपक्षस्य प्रस्तावः नैयायिकैः कथं क्रियते इति सोऽयं पक्षः। अन्तिमे पुनः वैयाकरणानामपि आशयं तत्र प्रकटयामः। प्रधानाः एते विषयाः अद्य चर्चयिष्यन्ते। व्यक्तिभानविमर्शः, कथं व्यक्तिः पदार्थे व्यक्तिः दृश्यते, व्यवहारे व्यक्तिरेव दृश्यते इति कथम् इति तद्विषये किञ्चित् वयम् अद्य विचारयामः। आनन्त्येपि हि भावानाम् इति काचित् कारिका दृश्यते तत्र कुमारिलभट्टस्य। तया कारिकया अपि व्यक्तिपक्षस्यैव गदाधरभट्टाचार्यस्य शक्तिवादे तया कारिकया अपि व्यक्तिपक्षस्य उपस्थापनं नैयायिकैः क्रियते। सोऽपि विषयः अद्य अस्माभिः विमृश्यते। पुनः शक्तिग्रहं व्याकरणोपमानं कोशाप्तवाक्याद् व्यवहारतश्च इति कारिकया व्यवहारस्य प्राधान्यात् व्यक्तिपक्ष एव ज्यायान् इति नैयायिकोक्तम् अद्य किञ्चित् विचारयामः। तन्न इति आरम्भः अनेन प्रतीकेन ग्रन्थे भवति। नाम इतः पूर्वं जातिपक्षम् अङ्गीकुर्वाणाः मीमांसकाः स्वमतानि तत्र उपस्थापितानि मीमांसकैः तानि मतानि अनूद्य इदानीं तन्न इति नैयायिकोक्त आशयं प्रकटयति नागेशः। तन्न इति अर्थात् तथा न भवति इति नैयायिकानाम् आशयः। किमर्थम् इति चेत् तत्र कारणम् उच्यते। गोत्वमस्ति इत्यर्थे अन्वयानुपपत्त्यभावेन गौरस्ति इति प्रयोगे व्यक्तिभान अनापत्तेः। इदानीं गोत्वमस्ति इति इत्यर्थे तत्र पूर्वं तैः लक्षणा अङ्गीक्रियते। गामानय इत्यादिषु प्रयोगेषु गौः गोत्वजातिः जातिम् आनेतुं न शक्यते इति कृत्वा तत्र लक्षणया व्यक्तेः आरोपो भवति इति। लक्षणा वस्तुतः कुत्र उच्यते इत्युक्ते यत्र शक्त्या बोधो न भवति, शक्तिः यत्र बाधिता भवति, अनुपपत्तिः शक्ति बोधस्य अनुपपत्तिः यत्र तत्र लक्षणा आश्रियते। इदानीं नैयायिकाः अत्र वदन्ति गोत्वमस्ति इत्यर्थे अन्वयानुपपत्त्य अभावेन, गोत्वम् अस्ति इत्युक्ते सत्तार्थकधातुना सह गोत्वम् इत्यस्य अन्वयो भवितुं नार्हति इति कृत्वा गौरस्ति इति प्रयोगे व्यक्तिभान अनापत्तेः, तत्र व्यक्तेः लक्षणया व्यक्तिभानं भवितुं नार्हति। सत्तार्थक असधातोः प्रयोगे लक्षणया यद्यपि गौः इति उच्यते तथापि सत्तार्थकधातुना सह तस्य अनुपपत्या तादृशीं लक्षणां स्वीकर्तुं न शक्यते इति कृत्वा एतादृशस्थलेषु नूनं व्यक्तिः एव अङ्गीकार्या। गौरस्ति इत्युक्ते गोव्यक्तिः अस्ति इत्यर्थः। लक्षणया तत्र व्यक्तिम् उपस्थापयितुं न शक्यते। किमर्थम् इत्युक्ते लक्षणा कुत्र भवति इत्युक्ते यत्र अन्वय अनुपपत्तिः भवति तत्र लक्षणा आश्रियते। अत्र लक्षणा अन्वय अनुपपत्तिः नास्ति। सत्तार्थक असधातुना सह गोत्वस्य अन्वयसम्भवात् अन्वय अनुपपत्त्य अभावेन तत्र लक्षणया व्यक्तिम् उपस्थापयितुं न शक्यते इति कृत्वा
नूनम् एतादृशेषु स्थलेषु व्यक्तिरेव अङ्गीकार्या भवति। किञ्च अग्रे पुनः स्वमतं प्रकटयन्ति नैयायिकाः व्यक्तीनाम् आनन्त्येपि शक्यतावच्छेदकजातेरुपलक्षणत्वेन इति अयं कश्चन प्रधानः विषयः अस्माभिः अवधेयः वर्तते। व्यक्तीनाम् आनन्त्येपि यद्यपि किमर्थं ते व्यक्तिपक्षं नाङ्गीकुर्वन्ति इत्युक्ते व्यक्तीनाम् आनन्त्यमस्ति, इयत्ता नास्ति व्यक्तीनाम् इति कृत्वा गौरवदोषो भवति इति तेषाम् आशयः। तथापि तथापि व्यक्तिपक्षः एव ज्ञायान् इति कथम् इति चेत् नैयायिकाः वदन्ति व्यक्तीनाम् आनन्त्येपि शक्यतावच्छेदकजातेः जातिस्तत्र उपलक्षणत्वेन व्यवह्रियते, नाम बोधकत्वेन। तत्र जातिः तत्र पृथक् पदार्थः नास्ति, व्यक्तिमेव बोधयति जातिः इति कृत्वा जातेः ऐक्यमेव अस्ति। अतः व्यक्तिपक्ष अङ्गीकारेपि जातिः व्यक्तिं बोधयितुं जातिरेव उपतिष्ठते। एवं च जातेः पृथक् पदार्थत्वं नास्ति, अपि तु जातिः बोधिका अस्ति। उपलक्षणपदस्य अत्र बोधिका इत्यर्थः। एवं च बोधिका भवति जातिः इति कृत्वा शक्यतावच्छेदकमेव भवति। यतोहि व्यक्तिः या अस्ति तां व्यक्तिं बोधयितुं जातिरेव तत्र उपतिष्ठते इति कृत्वा शक्यतावच्छेदकजातेरुपलक्षणत्वेन तद् ऐक्येन सर्वासु व्यक्तिषु जातिस्तु एक एव भवति इति कृत्वा जातिः पृथक् पदार्थः न, अपि तु व्यक्तिं बोधयितुम् उपक्रमते इति कृत्वा तत्र उपलक्षणत्वेन तद् ऐक्येन, नाम जात्याः सर्वासु व्यक्तिषु ऐक्येन तादृशजात्युपलक्षितव्यक्तो, एवं च जात्या बोध्यते, उपलक्षणं नाम बोधकम्, एवं च जात्या उपलक्षितव्यक्तौ जातिद्वारा व्यक्तिः बोध्यते, तादृशजात्युपलक्षितव्यक्तौ शक्तिस्वीकारेण अनन्तशक्तिकल्पन अविरहेण अगौरवात्। एवं च जात्या या व्यक्ति अङ्गीक्रियते तादृशव्यक्तीनाम् आनन्त्यं नास्ति, जातिस्तु सर्वासु व्यक्तिषु एकैव तिष्ठति। एवम् अतः सर्वासु व्यक्तिषु था अन्वयः सम्भवति इति कृत्वा तादृशजात्युपलक्षितव्यक्तौ शक्तिस्वीकारेण एवं जात्युपलक्षितव्यक्तौ शक्तिः अङ्गीकार्या इति कथनस्य अभिप्रायः। न केवलं व्यक्तौ एव, अपि तु जात्युपलक्षितव्यक्तौ शक्तिः अङ्गीकार्या, तेन गौरवदोषोऽपि न भवति। गौरवदोषो भवति इति कृत्वा खलु जातिपक्षः अङ्गीक्रियते मीमांसकैः। इदानीं जात्युपलक्षितव्यक्तौ शक्तिः इति उच्यते चेत् सर्वासु व्यक्तिषु जातिः एकैव भवति इति कृत्वा तत्र गौरवदोषम् आपादयितुं न शक्यते इति तदेव मूले नागेशः अनुवदति नैयायिकमतं। तदैक्येन नाम जात्याः ऐक्येन तादृशजात्युपलक्षितव्यक्तौ शक्तिस्वीकारेण अनन्तशक्तिकल्पन अविरहेण, अनन्तशक्तिकल्पनायाः आवश्यकता एव न भवति। यतोहि सर्वासु व्यक्तिषु अनुस्यूततया जातिः एकैव भवति इति कृत्वा शक्तिस्वीकारेण अनन्तशक्तिकल्पन अविरहेण अगौरवात्, अतः गौरवदोषो न भवति इति आशयः। तस्य तथा कथं ग्रहीतुं शक्यते, यदि सः न पृथक् पदार्थः तर्हि तस्य उपलक्षणत्वेन कथं ग्रहीतुं शक्यते इति चेत् सः प्रदर्शयति लक्ष्यतावच्छेदकतीरत्वादिवत् शक्यतावच्छेदकस्यापि अवाच्यत्वे दोषाभावात्। यथा लक्ष्यतावच्छेदकः तीरः भवति, तीरं वा भवति, परन्तु तीरत्वम् अपि यथा लक्ष्यतावच्छेदकेन अङ्गीक्रियते, एवं च तस्य भानं यथा नास्ति, तथैव शक्यतावच्छेदकस्य अवाच्यत्वेपि दोषो न भवति इति कृत्वा जात्युपलक्षितव्यक्तौ शक्ति अङ्गीकारे न कोऽपि दोषः इति उच्यते। किञ्च अपरम् अपि यत् प्रदर्श्यते मीमांसके, यत् नागृहीतविशेषणवृद्धिर्विशेष्य उपजायते इति न्यायेन जातिरेव पदार्थः इति तस्य न्यायस्यपि अनुवादम् एवं कुर्वन्ति नैयायिकाः। नागृहीत इति न्यायस्य विशेषणविशिष्टविशेष्यबोधः, नागृहीतविशेषणा बुद्धिर्विशेष्य उपजायते इत्यत्र अगृहीतविशेषणा इति पदेन विशेषणविशिष्टविशेष्यबोधः, केवलं विशेषणस्य बोधो न भवति,
विशेषण विशिष्ट विशेष्यस्य बोध इति विशिष्टबोध एव सः न्यायः, विशिष्टबोधमेव प्रकाशयति स न्यायः। अतः तत्र केवलं विशेषणपदम् अङ्गीकृत्य तत्र जातिरेव पदार्थः इति न वक्तव्यम्, अपि तु नागृहीता इति न्यायस्य विशेषणविशिष्टविशेष्यबोध, एवं च विशेषण नाम जातिः, विशेष्य नाम व्यक्ति, एवं च जातिविशिष्टव्यक्ति, जात्युपलक्षित व्यक्तिः इति तेषाम् आशयः। अतः तेन न्यायेनापि यः विषयः प्रतिपाद्यते, जातिपक्षम् उद्धरन्ति मीमांसकाः, सोऽपि तेन न्यायेनापि व्यक्तिपक्षः एव तत्र अवशिष्यते। अतः उच्यते नागृहीत इति न्यायस्य विशेषणविशिष्टविशेष्यबोधे तात्पर्येऽपि त्वदुक्ततात्पर्ये मानाभावात्। भवता यदुच्यते, भवद्भिः मीमांसकैः यदुच्यते, यत् तत्र नागृहीत विशेषणा बुद्धिर्विशेष्य उपजायते इत्यतः विशेषणा बुद्धि इति कथनेन जातिरेव इति भवदुक्ततात्पर्ये किमपि प्रमाणं नास्ति। अतः नागृहीत विशेषणा इत्युक्ते विशेषणविशिष्टविशेष्य इति एवं बोधः तत्र कल्पनीयः। एवं च जातिविशिष्टव्यक्ति इति एवं जात्युपलक्षितव्यक्ति इति तत्र वक्तव्यमस्ति। भवदुक्तकथने किमपि प्रमाणं नास्ति, भवदुक्ततात्पर्ये किमपि प्रामाण्यं नास्ति। तदेव उच्यते जातेः उपलक्षकत्वेन तदाश्रय सकलव्यक्तिबोधेन व्यक्त्यन्तरबोध अप्रसङ्गभङ्गाच्च। इदानीं तृतीयोऽपि आरोपः तैः प्रदर्शितः आसीत् यद् व्यक्तिपक्ष अंगीकारे एकस्यां व्यक्तौ शक्ति अंगीकारे अपरस्यां व्यक्तौ पुनः शक्तिः नोपतिष्ठते इति यः दोषः उद्भावितः सोऽपि दोषो न भवति। कथमित्युक्ते जातेः उपलक्षकत्वेन तदाश्रय सकलव्यक्तिबोधने, जात्युपलक्षितव्यक्ति इति एवं बोधने, जाति उपलक्षकत्वेन तदाश्रय सकलव्यक्तिबोधने, गोत्वजाति उपलक्षित सकलगो व्यक्तिः इति एवं बोधने व्यक्त्यंतर बोध अपरस्यां व्यक्तो बोधो न भवति इति कथयितुं न शक्यते इदानीं। यतोहि अपरापि व्यक्तिः जात्युपलक्षित व्यक्ति इति कथनेन सर्वापि जात्युपलक्षित सर्वापि व्यक्तिः सकृदेव अवगम्यते। अतः तादृश बोध अप्रसंगः न प्रसज्यते इति सोऽपि तस्यापि इदानीं खण्डनं प्रसंगभङ्गाच्च इति। स च बोध अप्रसंग भंगः अत्र भवति इति आशयः। तदाह तत्र पुनः मीमांसकाः तंत्रवार्तिके तावत् विशेषतया उच्यते आनन्त्येपि हि भावानाम् एकं कृत्वोपलक्षणं। तत्र वार्तिके भट्टकुमारिलभट्टेन अनेन श्लोकेन अथवा अनया कारिकया अपि तावत् व्यक्तिपक्षमेव ते प्रकाशयन्ति इति। आनन्त्येपि हि भावानाम् एकं कृत्वोपलक्षणं शब्दः सुकरसम्बन्धो न च व्यभिचरिष्यति इति। आनन्त्येपि नाम व्यक्तीनाम् आनन्त्येपि भावानां, भावः नाम भाव्यते उत्पाद्यते अनेन इति व्युत्पत्त्या भावशब्दस्य व्यक्तिः इति अर्थः। एवं च भावानाम् आनन्त्येपि एकं कृत्वोपलक्षणं, परन्तु आनन्त्येपि तत्र जातिस्तु एकैव अस्ति इति कृत्वा उपलक्षितजातिस्तु एकैव अस्ति इति कृत्वा एकं कृत्वोपलक्षणं कृत्वा उपलक्षणं नाम जात्या उपलक्षणं शब्दः सुकरसम्बन्धो, अतः एकस्यां व्यक्तौ बोधे पुनः अपरस्यां व्यक्तौ बोधो न भवति इति तथा व्यभिचारः नास्ति। यतोहि जात्योपलक्षितव्यक्ति अंगीकारे तज्जातीय सकलव्यक्तीनामपि बोधो भवति, सकृदेव भवति इति कृत्वा तथा व्यभिचारो न दृश्यते। युक्तं हि एतत् अग्रे पुनः प्रमाणमपि प्रदर्शयति यद् व्यक्तिपक्ष अंगीकारे एव युक्ततरं भाति। किमर्थम् इत्युक्ते प्रसिद्धोऽयं श्लोकः, प्रसिद्धेयं कारिका विद्यते यत् शक्तिग्रहः कथं भवति इति चेत् तत्र कानिचन उपकरणानि शास्त्रकृद्भिः निर्दिष्टानि सन्ति। एतैः उपकरणैः तावत् शक्तिग्रहो भवति इति। शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्याद् व्यवहारतश्च वाक्यस्य शेषाद् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः इति।
शक्तिग्रहं कथं कथं भवति इत्युक्ते व्याकरणेन, उपमानेन, कोशेन, आप्तवाक्येन, व्यवहारेण इति एवं क्रमेण शक्तिग्रहः भवति। तत्र शक्तिग्राहकेषु व्यवहारः तावत् मूर्धन्यभूतः भवति इति कृत्वा व्यवहारः तावत् व्यक्तिपक्षे एव दृश्यते। तत्र शक्तिग्रहं व्याकरणोपमानकोशाप्तवाक्याद् व्यवहारतश्च इति अनया कारिकया शक्तिग्रहं तावत् एतैः उपकरणैः शक्तिग्रहो भवति। तत्र व्यवहारः तावत् प्रधानः मूर्धन्यभूतः भूतम् उपकरणं भवति ग्रहे। व्यवहारस्तावत् लोके दृश्यते, व्यक्तौ एव व्यवहारः दृश्यते। घटमानय, घटेन जलमाहर इत्यादिषु वाक्येषु घटत्वजात्या अथवा घटत्वजातेः आनयनं न सम्भवति, अथवा घटत्वजात्या जलस्य आहरणं भवितुं नार्हति इति कृत्वा तत्र व्यक्तिः एव अङ्गीक्रियते। एवं च घटेन जलम् आहर इत्युक्ते घटव्यक्त्या जलम् आहर, घटम् आनय इत्युक्ते घटव्यक्तिम् आनय इति व्यक्तिपक्ष एव व्यवहारे दृश्यते इति कृत्वा अनया कारिकयापि तावत् व्यक्तिरेव बोधे कारणं भवति इति तदेव उच्यते। इत्येतेषु शक्तिग्राहकशिरोमणि व्यवहारो व्यक्तावेव शक्तिं ग्राहयति इति गवादिपदेन लोके व्यक्तिरेव। गौः इति कथनेन गोत्वं कोऽपि नावगच्छति, अपि तु गोपदार्थमेव अवगच्छति इति कृत्वा गवादिपदेन लोके व्यक्तिरेव बोधात् इति एवं क्रमेण नैयायिकाः तावत् जात्युपलक्षितव्यक्तौ शक्तिम् अङ्गीकुर्वन्ति। मीमांसकाः जातावेव शक्तिम् अङ्गीकुर्वन्ति। एतत् सर्वं विमृश्य इदानीं नागेशः स्वमतं प्रकाशयति। वस्तुतस्तु न हि आकृतिपदार्थकस्य द्रव्यं न पदार्थः इति स्वरूपसूत्रभाष्यात् विशिष्टमेव वाच्यं। न हि तत्र भाष्ये तावत् स्वरूपसूत्रे स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रे भाष्यकारेण न हि आकृतिपदार्थकस्य द्रव्यं न पदार्थः इति उक्त्वा, नाम आकृतिः नाम जातिकथनेन द्रव्यं न भासते इति न, अथवा द्रव्यम् इति कथनेन जातिः न भासते इति न, अपि तु उभयमपि विशिष्टमेव भासते इति कृत्वा जातिविशिष्टव्यक्तौ शक्तिः अथवा व्यक्तिविशिष्टजातौ शक्तिः इति वैयाकरणानाम्। अतः तथैव अङ्गीकृत्य पाणिनिना अपि सूत्राणि विरचितानि। क्वचित् जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इति उक्त्वा जातिपक्षमेव समर्थयन्ति सूत्रकाराः। अपरत्र तावत् पुनः स्वरूपाणाम् एकशेष एकविभक्ति इति उक्त्वा व्यक्तिपक्षमपि अङ्गीकुर्वन्ति। एवं च न केवलः जातिरेव पदार्थः अथवा न व्यक्तिः एव पदार्थः, अपि तु जातिविशिष्टव्यक्तिः पदार्थः अथवा व्यक्तिविशिष्टजातिः पदार्थः इति तथैव अभ्युपेयम् अस्ति। अतः नागेशः मूले लिखति, वस्तुतस्तु न हि आकृतिपदार्थकस्य द्रव्यं न पदार्थः इति स्वरूपसूत्रभाष्यात् विशिष्टमेव वाच्यं, तथैव अनुभवादपि। लोकेपि तथैव गौः इति कथनेन गो व्यक्तिरपि अनुभूयते, गोत्वजातिरपि तत्र अनुभूयते। मनुष्यः इति कथनेन मनुष्यव्यक्तिः अपि अनुभूयते, आकारोपि अनुभूयते, मनुष्यत्वमपि तत्र भवति इति एवं तथा लोके अनुभवः अस्ति। एवं च अनुभवसिद्धस्य लाप अनर्हत्वाच्च यद् अनुभूयते अस्माभिः तत्र अपलापं कर्तुं न शक्यते, अन्यथा वक्तुं न शक्यते। अनुभूयते तथा च अस्माभिः यद् जातिरपि भासते, व्यक्तिरपि भासते। तस्मात् वैयाकरणानां निकाये जातिविशिष्टव्यक्तौ अथवा व्यक्तिविशिष्टजातौ शक्तिः अंगीक्रियते। आज के इस व्याख्यान में हम नामार्थ के विषय में इससे पहले जो चर्चा की है कि नामार्थ क्या है, नाम मतलब प्रातिपदिक, प्रातिपदिक का अर्थ क्या है, तो इसके विषय में भूषणसार इत्यादि में पंचकम प्रातिपदिकार्थ ऐसा कह के एकम द्विकम त्रिकम चाथ चतुष्कम पंचकम तथा इस कारिका के माध्यम से जाति, फिर जाति व्यक्ति, फिर जाति व्यक्ति लिंग, फिर जाति व्यक्ति लिंग संख्या और जाति व्यक्ति लिंग संख्या कारक, ये पांचों नामार्थ है या प्रातिपदिकार्थ है ऐसा बताया।
इसमें जाति पक्षवादी मीमांसक हैं, व्यक्ति पक्षवादी न्यायिक हैं, जाति विशिष्ट व्यक्ति अथवा व्यक्ति विशिष्ट जाति पदार्थ है, ये व्याकरणों का मानना है। फिर लिंग भी पदार्थ है और संख्या भी पदार्थ है और कारक भी पदार्थ है, ऐसा चर्चा ग्रंथ में किया गया है। इससे पहले हमने जाति मीमांसक के द्वारा बताया गया जाति पदार्थ के विषय में हमने चर्चा किया। अब आज व्यक्ति पक्ष का जो समर्थक हैं न्यायिक, उनके मत का विमर्शन करेंगे। उसमें व्यक्ति कैसे भाषित होता है पदार्थ में, जब हम कोई भी वाक्य सुनते हैं तो व्यक्ति कैसे प्रतिभाषित होता है, उदाहरण के साथ हम देखेंगे। फिर आनंत्य ही भावानाम आनंत्येपि ही भावानाम इत्यादि तंत्र वार्तिक में जो भट्ट पाद ने श्लोक लिखा है, उस श्लोक में भी व्यक्ति पदार्थ माना गया है, तो उसके द्वारा भी व्यक्ति पदार्थ का साधना यहाँ करेंगे। तीसरी बात, शक्तिग्रहम व्याकरणोपमानम कोशाप्त वाक्याद व्यवहार तश्च इत्यादि कारिका में व्यवहार जो है वो शक्तिग्रह में प्रधान कारण है, और व्यवहार यही देखा जाता है कि व्यक्ति का ही बोध होता है, जाति बोध तो बाद में होता है। गामाना इत्यादि कहने से गो व्यक्ति को लाया जाता है, गो तो जाति को लाया नहीं जाता है। इसलिए इस व्यवहार के कारण भी व्यक्ति ही पदार्थ है, ऐसा ये मत जो न्यायिकों का है उसके विषय में चर्चा करके फिर आगे व्याकरणों का मत नहीं आकृति पदार्थ कस्य द्रव्यम न पदार्थ, इस भाष्य से जाति विशिष्ट व्यक्ति में शक्ति है, ऐसा अंगीकार करते हैं। इससे पहले जो मीमांसक बोले थे कि गामाना या इत्यादि स्थल में गोत्वम ला नहीं सकते हैं, गोत्व जाति को ला नहीं सकते, इसलिए वहाँ गोत्व जाति का जो आश्रय है गो व्यक्ति, उसमें लक्षणा से बोध कर लेंगे, इसलिए कोई समस्या नहीं होती है, ऐसा वहाँ समाधान दिए हैं। तो उसको बोल रहे हैं कि तन्ना, न्यायिक बोल रहे हैं ऐसा नहीं, हर जगह आप लक्षणा के द्वारा व्यक्ति का उपस्थापन नहीं कर सकते। गौहु अस्ति इत्यादि कहेंगे तो यहाँ गोत्व का अस्ति इस सत्ता रूपी क्रिया के साथ अन्वय में कोई अनुपपत्ति नहीं हो रही है, और जहाँ अनुपपत्ति होगी नहीं वहाँ आनयन क्रिया के साथ अनुपपत्ति हो रही है, इसलिए लक्षणा के द्वारा आप वहाँ व्यक्ति का उपस्थापन लक्षणा के द्वारा कर रहे हैं। गोरस्ति इत्यादि प्रयोग में सत्तार्थक इस धातु के साथ गोत्व का अन्वय अनुपपत्ति नहीं हो रही है, अन्वय आराम से हो जा रहा है। जब अन्वय हो जा रहा है तो फिर अन्वय अनुपपत्ति जहाँ ना हो वहाँ लक्षणा ले नहीं सकते, तब लक्षणा जब नहीं ले सकते तो फिर व्यक्ति का भान ही नहीं होगा, तो हर जगह आप लक्षणा से काम नहीं चला सकते। दूसरी बात, व्यक्ति नाम आनंत्येपि शक्यतावच्छेदक जाते हैं उपलक्षणत्वेन, यदि ये जो दूसरा कारण बताए कि व्यक्ति अनंत है इसलिए व्यक्ति पक्ष में गौरव है और जाति एक है, जाति पक्ष में लाघव है, ऐसी कोई बात नहीं है, क्योंकि व्यक्ति के अनंत होने पर भी जो जाति है वो उपलक्षक है। उपलक्षण मतलब बोधिका है, जाति कोई स्वतंत्र पदार्थ नहीं है, अपितु व्यक्ति का बोधिका है वो, इसलिए व्यक्ति बोधिका होने के कारण शक्यतावच्छेदक भी उसमें है। जब शक्यतावच्छेदक है तो जाति एक होने के कारण, सकल व्यक्ति में जाति एक होने के कारण जो आप गौरव बोल रहे थे वो गौरव होगा ही नहीं। दूसरी बात, शक्यतावच्छेदक का वहाँ भान फिर क्यों नहीं होता है, जाति का भान फिर क्यों नहीं होगा? तो कहते हैं कि जब कभी कभी क्या होता है कि गंगायाम घोषा इत्यादि में लक्ष्य जो है वो तीर है, तथापि लक्ष्यतावच्छेदक तीरत्व मानते हैं, पर उसका भान नहीं होता है वहाँ शब्द बोध पर। ऐसे यहाँ भी जाति का भान नहीं होता है, इसलिए उसमें कोई दोष नहीं है। तीसरी बात आप जो बताए थे कि नागृहित विशेषणा बुद्धि विशेष्य उपजायते, इस न्याय से जाति ही पदार्थ है, ये भी नहीं कह सकते। क्यों? क्योंकि नागृहित विशेषणा बुद्धि में जो विशेषणा बुद्धि बोले हैं वहाँ विशेषण विशिष्ट विशेष्य बोध ऐसा कहा जाए, इसलिए वहाँ केवल जाति का समर्थन नहीं है उस न्याय से, अपितु जाति विशिष्ट व्यक्ति का समर्थन है, इसलिए उस न्याय से भी आप जाति पक्ष का समर्थन नहीं कर सकते हैं। और भी तंत्र वार्तिक में भट्ट पाद ने कहा है कि आनंत्येपि ही भावानाम एकम कृत्वोपलक्षणम, यद्यपि भाव शब्द यहाँ व्यक्ति परक है, भाव्यते उत्पाद्यते इति भावः नाम व्यक्ति, आनंत्येपि ही भावानाम यद्यपि व्यक्तीनाम आनंत्यम तथापि उपलक्षणतया जाति उपलक्षणत्वा एकम एक एव भवति इति कृत्वा
शब्द सुकर संबंध, अतः एक शब्द के अंगीकार करने से अपर शब्दों का भी व्यभिचार नहीं होता, उसका ग्रहण सहजतया हो जाता है, क्योंकि सभी में जाति समान है। इस प्रकार से तंत्र वार्तिक के श्लोक के माध्यम से भी हम व्यक्ति को ही पदार्थ मानेंगे, जाति उपलक्षित व्यक्ति को ही प्रधान मानेंगे। तीसरी बात है कि शक्ति ग्रह में कुछ कारण बताए गए हैं, कैसे शक्ति ग्रह होता है, शब्दों में शक्ति ग्रह कैसे होता है। तो उसके लिए प्रसिद्ध ये कारिका सब जानते ही हैं। शक्ति ग्रहम व्याकरणोपमान कोशाप्त वाक्याद व्यवहारतश्च। शक्ति ग्रह जो है व्याकरण के द्वारा, उपमान शब्दों के द्वारा, कोश के द्वारा, आप्त वाक्य के द्वारा और व्यवहार के द्वारा शक्ति ग्रह होता है। और व्यवहार में यही देखा जाता है कि गाम आनय कहने से गो व्यक्ति का ही आनयन होता है, गोत्व जाति का आनयन नहीं होता है। तो व्यवहार शिरोमणि जो है शक्ति ग्रह का शिरोमणि जो है व्यवहार, वो यहाँ व्यक्ति पक्ष को ही समर्थन करता है, ना कि जाति पक्ष को। गवादिपदे न लोके व्यक्तिरेव वदात्। गौ अगर कहेंगे तो लौकिक व्यवहार में हम गाय गो पदार्थ को ही समझेंगे, गोत्व जाति को नहीं समझते। वस्तुतस्तु कह के आगे फिर बोलते हैं व्याकरण किंतु स्वरूप सूत्र भाष्य के आधार पे कहते हैं कि वहां भाष्यकार बोल रहे हैं कि नहीं आकृति पदार्थकस्य द्रव्यम न पदार्थ। आकृति मतलब जाति। आकृति कहने से द्रव्य नहीं वहां प्रतिभाषित होता है, या द्रव्य कहने से जाति नहीं प्रतिभाषित, आकृति नहीं प्रतिभाषित होता है, ऐसा नहीं है। जाति और व्यक्ति हमेशा प्रतिभाषित होते हैं, ये उस भाष्य का तात्पर्य है। और वैसा अनुभव भी होता है, जहां हम गाय कहेंगे, गो पदार्थ कहेंगे, तो वहां गो व्यक्ति और गोत्व जाति उभय प्रतिभाषित होता है। इसलिए जो अनुभव से सिद्ध है उसमें अपलाप हम नहीं कर सकते हैं। इसलिए व्याकरणों के मान्यता के अनुसार जाति विशिष्ट व्यक्ति में ही शक्ति मानी गई है। यही व्याकरणों का निष्कर्ष है। धन्यवाद।